गणेशशारदा गुरुभ्यो नमः। हरः ओम्। अनुरागानन्दयुक्ता शिष्यवात्सल्यमूर्तये चन्द्रशेखरशिवाचार्यं सद्गुरुं प्रणमाम्यहं। यशिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयो संस्मृणातुं सां सर्वतो जयमङ्गलं। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवलं तदेव गौरीपदे तेऽङ्घ्रियुगं स्मरामि। लाभस्तेषां जयस्तेषां कुशस्तेषां पराभवा येषामिन्दुर्दश्यामो हृदयस्थो जनार्दनां। वक्रतुण्डमहाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्री सिद्धिविनाशमिदेवतामुद्दिश्य श्री सिद्धिविनाशमिदेवता प्रीत्यर्थं स्वस्ति श्री शार्वरीनाम संवत्सरे फाल्गुणमासे शुक्लपक्षे चवति शुभऋतौ वासरशुभवासुक्तायां बुधवारे प्रातःकाले शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषणविशिष्टायामस्यां शुभऋतौ अस्मितमानस्य गोत्रोद्भवस्य शुभराजगोत्रोद्भवस्य शेषायनमदयस्य दुर्गाम्भानमदयस्य कृष्णसाई भार्गवनमदयस्य सूर्यशिरीषनमदयस्य सहकुटुम्बस्य पगडिबालगोत्रोद्भवस्य किरणरेड्डिनमदयस्य मञ्जुनमदयस्य चरितनमदयस्य कौशिकनमदयस्य सहकुटुम्बस्य मुपर्षऋषिगोत्रोद्भवस्य सुरेशनमदयस्य शान्तिनमदयस्य वैष्णवीनमदयस्य सत्यम्मनमदयस्य सहकुटुम्बस्य पगडिबालगोत्रोद्भवस्य शिखरं नागवेङ्कटसत्यनारायणबाब्जिनमदयस्य लक्ष्मी हेमन्तनमदयस्य षण्मुखीनमदयस्य हविष्मानमदयस्य रामशकुन्तलनमदयस्य सहकुटुम्बस्य भार्गवगोत्रोद्भवस्य सुब्बरावनमदयस्य कवितानमदयस्य त्रिशानमदयस्य तेजस्नमदयस्य सहकुटुम्बस्य मधुऋषिगोत्रोद्भवस्य देवल्लश्रीनिवासनमदयस्य जयश्रीनमदयस्य अखिलप्रियनमदयस्य आश्रितनमदयस्य सहकुटुम्बस्य शिवगोत्रोद्भवस्य यादगिरिनमदयस्य मीराबाईनमदयस्य राजशेखरनमदयस्य दीप्तिनमदयस्य अंकितनमदयस्य कृत्तिकानमदयस्य श्रेयांशनमदयस्य कृष्णवेणमदयस्य चन्द्रशेखरनमदयस्य सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य ईश्वरीबाईनमदयस्य सन्निनमदयस्य शिवनमदयस्य सहकुटुम्बस्य मार्कण्डेय महामुनिगोत्रोद्भवस्य विवेकानन्दस्वामिनमदयस्य वीरवेङ्कटनमदयस्य काशीविशालाक्षिनमदयस्य विनीतानमदयस्य वीरवेङ्कटविक्रमनमदयस्य ज्वालानमदयस्य लक्ष्मीदेवी सेनो दुर्गादेवीनमदयस्य सहकुटुम्बस्य सपरिवारस्य भिण्डिकुलगोत्रोद्भवस्य राममोहननमदयस्य कृपावतीनमदयस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य कावेटिराजेशनमदयस्य कल्पनमदयस्य सहकुटुम्बस्य जनकमहर्षिगोत्रोद्भवस्य रामचन्द्ररावनमदयस्य पुल्लम्मनमदयस्य रविशङ्करनमदयस्य भवानीनमदयस्य नागलक्ष्मीनमदयस्य वैष्णवीनमदयस्य अक्षरानमदयस्य निहारनमदयस्य सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य मेघना आनन्दनमदयस्य लक्ष्मीवेणनमदयस्य शिरीषनमदयस्य स्वाति श्रीहान् सहस्र चन्द्रशेखर मानसा आद्य आश्विनमदयस्य सहकुटुम्बस्य यर्रगोत्रोद्भवस्य ज्ञानेश्वरनमदयस्य चन्द्रकर्णमदयस्य सहकुटुम्बस्य सपरिवारस्य श्वान्तवैनसगोत्रोद्भवस्य चिन्तलूरिविजयनमदयस्य हर्षनमदयस्य विजेतानमदयस्य हितेशनमदयस्य सहकुटुम्बस्य कौण्डिनसगोत्रोद्भवस्य रेलंगी हेमन्तकुमारनमदयस्य भार्गवीनमदयस्य श्रीजयनमदयस्य श्रीप्रियनमदयस्य पाण्डवलगोत्रोद्भवस्य श्रीनिवासनमदयस्य सरस्वतीनमदयस्य मनीषानमदयस्य वैष्णवीनमदयस्य सञ्जननमदयस्य सहकुटुम्बस्य शाण्डिल्यगोत्रोद्भवस्य निर्मलानमदयस्य वंशीकिरणनमदयस्य मानसा सुप्रीता ज्योतिका जगदीशनमदयस्य सहकुटुम्बस्य रागेश्वरगोत्रोद्भवस्य गजपतिरावनमदयस्य अश्विनीनमदयस्य तनिष्नमदयस्य ज्योतिप्रकाशनमदयस्य नारायणरावनमदयस्य सहकुटुम्बस्य रामाञ्जनेयगोत्रोद्भवस्य निर्मलानमदयस्य नवीनमदयस्य मरीतानमदयस्य
शमीकानमदेयस्य नैनिकानमदेयस्य सह कुटुम्बस्य कोडिशालगोत्रोद्भवस्य श्रीकान्तनामदेयस्य विश्वश्रीनामदेयस्य साये विक्रान्तनामदेयस्य गीतिकानामदेयस्य ऐश्वर्या कृष्णवेणी यादवनामदेयस्य सह कुटुम्बस्य कोडिशालगोत्रोद्भवस्य मधुनामदेयस्य रजितानामदेयस्य साईवरुणनामदेयस्य सतीशनामदेयस्य सुवर्णानामदेयस्य भरद्वाजगोत्रोद्भवस्य आनन्दरामचन्द्रनामदेयस्य सह कुटुम्बस्य पस्कुनीटिगोत्रोद्भवस्य नन्दगोपालनामदेयस्य देवकीदेवी श्रीनिवास विजयवासवी गायत्री नितेशनामदेयस्य सह कुटुम्बस्य इन्द्राचलगोत्रोद्भवस्य राधा चौधरीनामदेयस्य साई श्रीवल्लीनामदेयस्य वेङ्कटेशबाबुनामदेयस्य सहकुटुम्बस्य कोनपालगोत्रोद्भवस्य शिवशङ्कररेड्डिनामदेयस्य यशोधा शाढोनामदेयस्य सहकुटुम्बस्य काशीगोत्रोद्भवस्य कालीचरणनामदेयस्य सौम्यलक्ष्मीनामदेयस्य व्यापालगोत्रोद्भवस्य साकेतनामदेयस्य चरितानामदेयस्य शैवल्लगोत्रोद्भवस्य गोपालनामदेयस्य सन्तोषिनामदेयस्य हेमन्तनामदेयस्य पवन्नामदेयस्य सहकुटुम्बस्य हैमहर्षिगोत्रोद्भवस्य प्रतापनामदेयस्य महालक्ष्मीनामदेयस्य सहकुटुम्बस्य मार्कण्डेयगोत्रोद्भवस्य बोनम् उर्मिला पाण्डुनामदेयस्य बन्नी शैलजानामदेयस्य लक्कीनामदेयस्य लक्षितनामदेयस्य साईनामदेयस्य सहकुटुम्बस्य हैनद्दुलगोत्रोद्भवस्य सहदेवनामदेयस्य सुवर्णलतानामदेयस्य शशाङ्कनामदेयस्य गौतमीनामदेयस्य आरवनामदेयस्य सुजितनामदेयस्य रोपनानामदेयस्य रुक्मीनामदेयस्य गङ्गोत्रीगोत्रोद्भवस्य नरेश शीतलनामदेयस्य साहिती कीर्तन श्रीरामनामदेयस्य सहकुटुम्बस्य सपरिवारस्य अस्माकं सहकुटुम्बानां सपरिवाराणां यजमानस्य क्षेमस्थैर्या धैर्यस्थैर्या विजया अभया आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं यजमानस्य संकटदोष ग्रहदोष शत्रुदोष निवारणं श्री सिद्धिविनायक स्वामी देवता संपूर्ण अनुग्रह आशीर्वाद फलसिद्ध्यर्थम् ओम गंगे जमुने चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु गंगापूजां समर्पयामि। ओम प्रथमतः विनायकं ध्यात्वा ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीद साधनं श्रीमन्महागणाधिपतये नमो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः आद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखाम्बुजे शुद्ध पानीयं समर्पयामि शुद्धोदकस्नानम्। ॐ आपोहिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षुषे यो वः शिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ श्रीमन्महागणाधिपतये नमो नमः। शुद्धोदकस्नानं समर्पयामि शुद्ध पानीयं समर्पयामि। कुङ्कुमं काञ्चनं दिव्यं कामिन्यां कामसम्भवं कुङ्कुमेनाचिता शम्भो अतः शान्तिं प्रयच्छ मे श्री सिद्धिविनायक महास्वामिने नमो नमः। कुङ्कुमाभिषेकं समर्पयामि। ओम
काण्डात् काण्डा परोहन्ति परुषः परुषः परि एवानो दूर्वे रथनुसहस्रेण शतेन च। श्री सिद्धिविनायक महास्वामिने नमो नमः। हरिद्राभिषेकं समर्पयामि। हरिद्राभिषेकानन्तरं मूलेन शुद्धोदकेन स्नापयामि। अक्षताभिषेकं च करिष्येत्। ॐ अक्षतां धवलां दिव्यां तदन्तरमिश्रतान् अर्पयामि महाभक्त्या प्रसीद परमेश्वरा। श्री सिद्धिविनायक महास्वामिने नमो नमः। अक्षताभिषेकं समर्पयामि। अक्षताभिषेकानन्तरं क्षीराभिषेकः। ॐ आप्यायस्व समेदुते विश्वतः सोमवृष्णियं भवावाजस्य संगते। ॐ आप्यायस्व समेदुते विश्वतः सोमवृष्णियं भवावाजस्य संगते। श्री सिद्धिविनायक महास्वामिने नमो नमः। क्षीराभिषेकं समर्पयामि। क्षीराभिषेकानन्तरं पंचामृताभिषेकं समर्पयामि।